तब फागतम विधातुम वयमागता हि सर्वे कुर्मो मधुरवचोभिः शुभ स्वागतम त्वदीयम् तव स्वागतम विधातुम् अध्याक्ष रूप ब्रह्मा विष्णु स्वरूप मुख्यः अतिथि विशिष्टाशिष्टः खलु शंकरस्य रूपः अतिथिं त्रयं विलोक्यं मोमुद्यते सधेयं कुर्मो मधुरवचोभिः शुभ स्वागतं त्वदीयं तव स्वागतं विधातुं मम प्रांगणं पवित्रं पादार्पणेन ते धन्यं दिनं च जातं शुभदर्शनेन नो वै फलितं हि पूर्वपुण्यं यूयं समागतायत् कुर्मो मधुरवचोभिः शुभ स्वागतं त्वदीयं तव स्वागतं विधातुं जानामि नैव चिन्तां न हि पूजनं त्वदीयं मनसा विभावितां वै शुभभावपुष्पमाला विनयेन श्रद्धया च चरणे निवेदयामः कुर्मो मधुरवचोभिः शुभ स्वागतं त्वदीयं तव स्वागतं विधातुम् अभ्यागता सुसभ्यः सुसमागताश्च दूरात् पददात्मजातदोषं नु कथं निवारयामः मतिमन्दतां गतेयं तव स्वागतं हि सज्जन कुर्मो मधुरवचोभिः शुभ स्वागतं त्वदीयं तव स्वागतं विधातुं विद्यावतां गुरूणां पुरतः सुशोभितानां भावैश्च स्वागतार्थं गीतं त्विदं प्रणीतं मम कण्ठजातदोषः सर्वं निलीयतां हे कुर्मो मधुरवचोभिः शुभ स्वागतं त्वदीयं तव स्वागतं विधातुं वयमागता हि सर्वे कुर्मो मधुरवचोभिः शुभ स्वागतं त्वदीयम्